वर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं रामश्वं पुरुषाणम् अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारामार्द्रार्धसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तुते देव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयातु रत्नोषितमेभ्यो अध्वरेषु सनाश्च होतानव्यश्च सत्सि स्वाज्याग्ने तनुवं विप्रयस्वास्मभ्यञ्जसौ भगमाय च स्वा गोभिर्जुष्टमयुजो निषिक्तन्दवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीं लोक इह मादयन्ताम्